श्रीगणेशाय नमः। श्रीवेदपुरुषाय नमः। अथ रुद्राष्टाध्यायी पाठः। षडङ्गन्यासः। ॐ मनोजूतृजुखता माजस्य बृहस्पतिर्जज्ञमिमं तनोत्वरिष्टं जज्ञगुंसमिमं दधातु विश्वे देवाः सैहमादयं तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अबोध्यग्निः शमिधा जनानां प्रतिधेनुमिवायति मुखाशम्म जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रतेनाकमच्छ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानां मासन्ना पात्रं जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतश्पात् सम्बाहुभ्यान्दमति सम्पतत्रैर्द्यावा भूमि जनयं देव एकः। ॐ नेत्रत्रयाय वौषठ। ॐ मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्युद्रभामिनो वधीरः विखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परसुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते श्री साम्बुसदाशिवाय नमः। अथ प्रथमोऽध्यायः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् सह बृहत्युष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरे रथयो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः जदपूर्वं जक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं जेन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः शामजजो गुंखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वा निवजन्मनुख्या नेनीयते भीषुभ्रिवार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु।
हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वात् अतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वश्ये सानो जदन्ये नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोश्येहा भवत्पुनः ततो बिह्वं व्यक्रामत्सासना नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः संभृतं प्रखदाज्यम् पशुंस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च जे यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं श्रीष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो शासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानान् अवध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधध्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनोऽभ्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम्म इखाण हरिः ॐ आसुः सिसानो ब्रखभो न भीमो घनाघनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना द्युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तसहध्वं युधो नरैकुहस्तेन विष्णा सैकुहस्तैः सनिखङ्गिभिर्वसीस गुंसृष्टा स युध इन्द्रो गणेन स गुंसृष्टजित्सोमपा बाहु सर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षो हामित्रा अपबाधमानः प्रभञ्जत्सेनाः प्रमिणो युधा जयन्नस्माकमेद्यवितारथानां बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदङ्गोभिदं वज्रबाहुञ्जयन्तमज्म प्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम्
अविगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्चवनः प्रतनाखाड्डयुध्यो अस्माकगुंसेना अवतु प्रियुत्सु इंद्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्दोग्रह्म महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धरेखयमघवन्ना युधान्युसत्वनां मामकानां मनागुंसि उद्वृत्तहन् वाजिनान् निद्रथानान् जयन्तां जन्तुघोखाः अस्माकमिन्द्रः समृते खुद्वजे सुस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेवा अवता हवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणाङ्गानप्वे परेहि अभिप्रेहि निर्दह हर्षुशोके रन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्म सगुंसिते गच्छान् मित्रान् प्रपद्य श्वमामीखा कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्म गच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सथ असौजा सेना मरुतः परेषामभ्येतिन ओजसा स्पर्धमाना ताङ्गुहत तमसा पवृतेन जथामि अन्यो अन्नन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्म गच्छतु विश्वाहा सर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु हरिः ओम बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददज्ञपता वविहृतं वातजूतो जो अभिरक्षति त्मना प्रजाः पुपोख पुरुधा विराजति उद्युत्तञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकक्षाभुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जु आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं शमञ्जाथे तं प्रज्ञथा यम्बेनश्चित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुं स्वर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुं संगमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानां मुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तु खश्च आन इडाभिर्विदथे कुसुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जददकच्चवृत्तहन्नुदगा अभिसूर्ज सर्वं तदिन्द्रते वशे तरणृषदरे सतो ज्योतिष्कृतसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्या कर्तोर्विततगुं संजभार यद्देदयुक्तहरितः सदस्थादाद्रात्री वा सस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्योरुपस्थे अनन्तमन्यदृसदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बलमहा असि सूर्यबलादित्य महा असि महस्ते सतो महिमापनश्च ते धादेव महा असि वर्षूर्ज सर्वसा महा असि सत्रादेव महा असि मनहा देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जन्मान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदिता सूर्यस्य निर्गुंहसः पिप्रिता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौहौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतन्मृतञ्च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन् हरिः ओम ओम भू ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः
जामिकुङ्गिरसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा बदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिघक अहिश्च सर्वाञ्जं भयः सर्वास्य जातु धान्योद्धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैखा गुं हेड ईमहे असौजो वसर्पति नीलग्रीवो बिलोहितः उतैनङ्गोपा अदृसन्नदृसन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गधिः जाते हे त्रिमि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमलक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्तु विश्वतः अथौज इखुदिस्तवारे अस्मिन् निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः शुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधिः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अस्वैखुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविकमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जरायत्युखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भविष्यहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिविष्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः सृकायिभ्यो जिघागुंसद्भ्यो मुसृणतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविधन्तिभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च सिपिविष्टाय च नमो मीरुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिखीयसे च नमो
वृद्ध्याय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भ्याय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुखेणाय चासुरताय च नमः शूराय च बभेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुदिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विघ्राय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाजाय च नमः किगुंसिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गहुरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसभ्याय च जरस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुर्माणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानां गुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अंधसस्पदे दरिद्रनीललोहित आसां प्रजानां मेषां पशूनां माभ्येर्माङ्रोन्मोचनः किंचना ममत इमा रुद्राय तवशे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भीखजी शिवा ऋतश्च भीखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणुक्तो परितेखस्य दुर्मतिरघायोः अवस्थिरामगवद्व्यस्तनुखवीडवस्तोकायतन याय मृड मीदुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वशान आचर पिनाकं बिभृदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो निवस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाहुवो तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेखागुं सहस्रजोजने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अंतरिक्षे भवा अधि तेखागुं सहस्रजोजने बधन्वानि तन्मसि नीलग्रीवाः अस्तिकण्ठा दिवगुं रुद्रा उपस्थिताः तेखागुं सहस्रजोजने बधन्वानि तन्मसि नीलग्रीवाः अस्तिकण्ठाः सर्वा अधः क्षमाचराः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे वृक्षे कुसस्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्धः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जे तीर्थानि प्रतरन्ति श्रिकाहस्तानि खङ्गिणः तेखागुं सहस्रजोजने वधन्वानि तन्मसि जेन्नेखु विदन्ति पात्रेखु पिबतो जनान्न तेखागुं सहस्रजोजने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुं सस्तदिशो रुद्रा वितस्थिरे तेखागुं सहस्रजोजने वधन्वानि तन्मसि
नमोऽस्तु रुद्रेभ्यो जे दिविजेखां बरिखमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेखान्यम्बे दधमः नमोऽस्तु रुद्रेभ्यो जे अंतरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेखान्यम्बे दधमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखा मन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोदीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्चनो द्वेष्टितमेखान्यम्बे दधमः ॐ स्वः ॐ भुवः ॐ भूः हरि ओम वयगुं सोमवृते तव वनस्तनोको विभृतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेव त्र्यम्बकं यथानो वस्य सस्रद्दथानः श्रेयसस्करद्दथानो व्यवसाययात् भेखजमसि भेखजङ्गवे स्वाय पुरुखाय भेखजम् सुखं मेघाय मेष्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूज्वतोतिः अवतदधन्वा पिनाकावसः कृत्तिवासा अहिगुं सन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं यद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामाशिश्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ओम उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासहुआश्चाभियुगुवाच विक्षिपः स्वाहा अग्निगुं हृदये नासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जक्ना सर्वमतश्नाभ्यामीशानमन्युना महादेवमन्तः परशब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौर्वृत्तेन रुद्रं दौर्वृत्तेनेन्द्रं पक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवश्यकण्ठ्यगुं रुद्रशान्तः पार्श्व्यमहादेवस्य जत्किच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचै स्वाहा त्वचै स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचै स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निष्कृते स्वाहा प्रायश्चित्ते स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्याङ्गुं स्वाहा हरिः ओम वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रशीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे सर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च मे आयुश्च मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नाम यश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखा च मे सुदिनञ्च मे जदनेन कल्पन्ताम्
जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे लयश्च मे जदनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रियश्च मे वसीयश्च मे यशश्च मे जदनेन कल्पन्ताम् ऊर्क च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे जयत्रञ्च म औद्विद्यञ्च मे जदनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चित्तञ्च मे नञ्च मे चुच्च मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च म रिद्धञ्च म रिद्धिश्च मे कृप्तञ्च म कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च वै जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च वेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिर्यश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीसञ्च मे त्रपुच मे जदनेन कल्पन्ताम् अग्निश्च म आपश्च मे बीरुधश्च म औषधयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिया च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथ्वी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समा च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मोपागुंसुश्च मे अन्तर्जामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाक्नीवतश्च मे हार्योजनश्च मे जदनेन कल्पन्ताम् श्रुतश्च मे तमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतभृच्च मे आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सक्करयोदिशश्च मे जदनेन कल्पन्ताम् वृतञ्च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जदनेन कल्पन्ताम् चतस्रश्च मे टौश्च मे टौश्च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्ताम् त्र्यविश्च मे त्र्यवि च मे दित्तिवाच्च मे दित्योहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्जवाच्च मे तुर्जोहि च मे जदनेन कल्पन्ताम् पष्टवाच्च मे पष्टोहि च म उक्षा च मे वसा च म इखवश्च मे बेहश्च मे नड्वाश्च मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हेमुग्धाय स्वाहा मुग्धाय वेनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहा आन्त्याय भवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्राय जन्ता सजमन ऊर्जे त्वा वृष्टे त्वां प्रजानां त्वाधिपत्याय
आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंश्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनोयज्ञेन कल्पतां मात्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पतां पुंस्वर्यज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदा नाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रवन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः सन्वरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकरतद्देवः पर्जन्यो अभिवरिखतु अहानिसं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमाशुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथ्विनो भवानिक्षरा निवेशनी यच्छानः सर्मसप्रथाः आपोहिष्टा मयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवो यशयाय जिन्वथ आपो जन यथाचनः द्यौहौ शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्ति ओखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्ष्यामहे धृते द्रिगुंहमां योक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्यासं नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय औषधीकुपयो दिव्यं तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः विष्णप्थेस्तो विष्णोः शूरशि विष्णोर्ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भविष्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः
अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम शिवो नामाशिश्वधितस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव यद्भद्रं तन्न आशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंरसो यस्साम सर्वेखां मे वैनमेतद् वेदानां गुंरसेनाभिखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु ओम यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्री पाठ सहित रुद्राभिषेक कर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम ओम श्री सांब सदा शिवार्पणमस्तु अथ उत्तरन्यासः ओम मनोजूतिर्जुखतामाजस्य बृहस्पतिर्जग्गमिमं तन्नो त्वरिष्ठं जग्गगुं शमिमं दधातु विश्वे देवाः सह्यमादयन्तामों प्रतिष्ठ ओम हृदयाय नमः ओम अबोध्यग्निः शमिधा जनानां प्रतिधेनुमिवायति मुखासम्म जिह्वा इव प्रभयामुज्जिहानाः प्रभानवः सिस्रतेनाकमच्छ ओम शिरसे स्वाहा ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं कविगुं सम्राजमतिथिं जनानां मासन्न पात्रं जनयन्त देवाः ओम शिखायै वषठ ओम मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु ओम कवचाय हुम ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् संबाहुभ्यान्दमति संपतत्रैर्द्यावा भूमि जनयन् देव एकः ओम नेत्रत्रयाय वौषठ ओम मानस्तोकेतनिये मान आयुखिमानो गोखुमानो अस्वैखुरीरिकः मानो वीरानुद्रभामिनो बधीर्हविखमन्तः सदमित्वा हवामहे ओमस्त्राय फट ध्यानम् ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमर्गणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं भगवते श्री सांब सदा शिवाय नमः उमा महेश्वराभ्यां नमः नमः पार्वती पतये हर हर महादेव शंभो। ओ